Srimad Bhagavad Gita, Chapter 1, Observing the Armies on the Battlefield of Kurukshetra. Srila Prabhupada की जय, श्रील गुरुदेव की जय। धृतराष्ट्रोवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामका पाण्डवाश्चैव किमकुर्वत सञ्जयः। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढोनं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजवचनमब्रवीत्। पश्येतां पाण्डुपुत्राणाम् आचार्यमहतीं च मुं व्यूढं द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वास भीमार्जुन समायुधि युयुधानो विराटश्च द्रुपदश्च महारथ। तिष्ठकेतुश्चेकितानकाशिराजश्च वीर्यवान् पुरोजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः। युधामन्युश्च विक्रान्त उत्तमौजश्च वीर्यवान् सौभद्रो द्रौपदेयश्च सर्व एव महारथ। अस्माकं तु विशिष्टा ये तान्निबोधद्विजोत्तम नायकमं सैन्यश्च संज्ञार्थं तान् ब्रवीमिति। भवान् भीष्मश्च कर्णश्च कृपश्च समतीञ्जय अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरमदर्थे त्यक्तजीविता नानाशस्त्रप्रहरणा सर्वे युद्धविशारद। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्व इदमेतेषां बलं भीमाभिरक्षितम्। अयनेषु च सर्वेषु यथा भागमवस्थितः भीष्म एवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनाडं विनोदुच्च शङ्खं दद्मो प्रतापवान्। ततः शङ्कश्च भैर्यश्च पाण्डवान् खगोमुख सहसैवाभ्यहन्यन्त स शब्दस्तुमुलो अभवत्। ततः श्वेतैर्हयैर्युक्तैर्महति स्यान्दने स्थितो माधवः पाण्डवैश्चैव दिव्यो शङ्खो प्रदद्मतु। पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जय पौण्ड्रं दद्मो महाशङ्खं भीमकर्मवृकोदरः। अनन्तविजयं राजकुन्तीपुत्रो युधिष्ठिरः नकुलसहदेवश्च सुघोषो मणिपुष्पकः काश्यश्च परमेश्वासः शिखण्डिश्च महारथ। धृष्टद्युम्न विराटश्च सात्यकिश्चापि राजितः। द्रुपदो द्रौपदेयश्च सर्वशः पृथिवीपतिः सौभद्रश्च महाबाहुः शङ्खं दद्मो पृथक् पृथक्। सघोषो धातराष्ट्राणां हृदयानि विदारयत् नाभश्च पृथिवीं चैव तुमुलोऽभ्यानुनादयन्। अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वज प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम पाण्डवः। ऋषिकेशं तदा वाक्यम् इदम् अहमहीपते। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थाप्य मे अच्युत यावानेतान् निरीक्ष्येऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यमस्मिन् रणसमुद्यमे। योत्स्यमानामवेक्ष्येऽहं य एते अत्र समागतः धातराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः। सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं। भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुरूणिति। तत्रापश्या स्थितान् पार्थ पितॄन् अथ पितामह आचार्यान् मातुलान् भ्रातॄन् पितॄन् पौत्रान् सखींस्ततः स्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि। तान् समीक्ष्य स कौन्तेय सर्वान् बन्धून् अवस्थितान् कृपया परयाविष्टो विसीदन्निदमब्रवीत्। अर्जुनोवाच दृष्ट्वेमं स्वजनं कृत्स्नयुयुत्समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति। विपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं श्रंसते हस्तात् त्वाक् चैव परिदह्यते। न च शक्नोमि अवस्थातुं ब्रह्मतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव। न च श्रेयनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृत्स्न न च राज्यं सुखानि च। किं नो राज्येण गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितां नो राज्यं भोगसुखानि च। त्व इमे अवस्थिते युद्धे प्राणां त्यक्त्वा धनानि च। आचार्य पितरः पौत्रास्तथैव च पितामहः मातुलः स्वाशुरः पौत्रः स्यालाः सम्बन्धिनस्ततः एतान्न हन्तुमिच्छामि ज्ञातोऽपि मधुसूदन। अपि त्रैलोक्यराज्यस्य हेतु किं नो मही कृते निहत्य धार्तराष्ट्रान्न कः प्रीतिः स्यात् जनार्दन। पापमेवाश्रयेदस्मान् हत्वैतानाततायिनं तस्मान्नारः वयं हन्तुं धार्तराष्ट्रान् सबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधवः। यदि अपि एतेन पश्यन्ति लोभोपतः चेतसः कुलक्षये कृतं दोषमित्रद्रोहे च पातकं कथं ज्ञेयमस्माभिः पापाद् अस्मान् निवर्तितुं। कुलक्षये कृतं दोषं प्रपश्यादिभिर्जनार्दन। कुलक्षये प्रणश्यन्ति कुलधर्म सनातन धर्मे नष्टे कुलं कृत्स्नम् अधर्मो अभिभवति युता। अधर्माभिभवात् कृत्स्न प्रदुष्यन्ति कुलस्त्रियस्त्रीषु दुष्टाशु वाष्णेय जायति वर्णशङ्करः। शङ्करो नरकायेव कुलज्ञानं कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रिय। दोषैरेतः कुलज्ञानं वर्णशङ्करकारके उत्सद्यन्ते जातिधर्मकुलधर्म शाश्वतः च शाश्वतः। उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीति अनुशुश्रम। अहो बत महत्पापं कर्तुम् अव्यवसिति वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यतः। यदि मम प्रतीकारम् अशास्त्रं शास्त्रपाणय धातराष्ट्ररणे हन्योस्तन्मे क्षेमतरं भवेत्। सञ्जय उवाच एवमुक्त्वा अर्जुनः सङ्ख्ये रथोपस्थतोपाविशत् विसृज्य शशारं च शरं चापं शोकसंविघ्नमानसः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे।
श्रील प्रभुपाद की जय। श्रील गुरुदेव की जय। चैप्टर 2। Contents of the Gita summarized. Srila Prabhupada ki jai. Srila Gurudev ki jai. Sanjay uvacha tam tatha kripaya vishtam ashruपूर्णा कुलेक्षणं विसीदन्तमिदं वाक्यमुवाच मधुसूदन। श्रीभगवान् उवाच कुतस्त्व कश्मलमिदं विषमे समुपस्थितमनारिजुष्टम स्वर्गम कीर्तिकर्म अर्जुन क्लैब्यमास्मगम पार्थनय तत्त्वयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्त्वा उत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन ईशुभिः प्रतियोत्सामि पूजारव अरिसूदनः। कुरूण हत्वा हि महानुभावान् श्रेयो भोक्तुं वैक्षमपि लोके हत्वार्थकामांस्तु गुरूणैहेव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मः कतरन्न गरीयो यद्वा जयेम यदि वा न जयेयुः यन् एव हत्वा न जिजीवशांस् ते अवस्थितः प्रमुखे धार्तराष्ट्रः। कार्पण्यदोषोपहत् स्वभाव पृच्छामि त्वां धर्मसम्मूढचेत यत् श्रेयः स्यान्निश्चिता ब्रूहि तन्मे शिष्यस्तेऽहं शादिमां त्वां प्रपन्नं न हि प्रपश्यामि ममानुपद्यात् यत् शोकमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमाम् असप्नां नृणां राज्यं सुराणामपि चाधिपत्यं। सञ्जय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्स्यति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेश प्रहसन् इव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पण्डित न त्व एवाहं जातु नासं न त्वां नेमे जनाधिप न च एवे न भविष्यामः सर्वे वयमतः परं। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति। मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखद आगमापायिनो अनित्यस्तां स्थितिक्ष्व भारत। यं हि न व्यथयन्ति ये ते पुरुषं पुरुषर्षभ समदुःख सुखं धीरं सोऽमृतत्वाय कल्पते। नासतो विद्यते भावो न भावो विद्यते सत उभयोरपि दृष्टो अनयोस्तत्त्वदर्शिभिः। अविनाशी तु तद्विधि येन सर्वम् इदं ततं विनाशम् अव्ययास्यस्य न कश्चित् कर्तुमर्हसि। अन्तवन्त इमे देह नित्यास्योक्ता शरीरिणः अनाशिनो अप्रमेयस्य तस्माद्युध्यस्व भारत। य एनं वेति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते व कदाचिन्नायं भूत्वा भविता व न भूयो अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। वेदाविनाशिनां नित्यं य एनम् अजम् अव्ययं कथं व पुरुषः पार्थ कं खादयति हान्तिकम्। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरो अपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्ति आपो न शोष्यति न मारुतः। अच्छेद्योऽयमदाह्योऽयमक्लेद्यो अशोष्य एव च नित्यः सर्वगतः स्थाणुरचलोऽयं सनातनः। अव्यक्तोऽयमचिन्त्योऽयमविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि। अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहु नैनं शोचितुमर्हसि। जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मादपरिहर्य अर्थेन त्वां शोचितुमर्हसि। अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तनिधनानि एव तत्र का परिदेवना। आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्य आश्चर्यवत् चैनमन्यः शृणोति श्रुत्वापि एनं वेद न चैव कश्चित्। देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वां शोचितुमर्हसि। सर्वधर्मान् स्वधर्मान् अपि चावीक्ष्य न विकम्पितुमर्हसि। धर्म्याद्धि युद्धात् श्रेयो अन्यात् क्षत्रियस्य न विद्यते। यदृच्छया च उपपन्नं स्वर्गद्वारम् उपावृतं सुखिनः क्षत्रिय पार्थ लभन्ते युद्धम् ईदृशम्। अथ चेत् त्वाम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते अव्ययाम् सम्भावितस्य च कीर्तिर्मरणादतिरिच्यते। भयाद् उपरतां मांस्यन्ते त्वां महारथः येषां च त्वां बहुमतो भूत्वा यास्यसि लाघवम्। अवाच्यवादांश्च बाहून् वदिष्यन्ति तवाहित निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किं। हतो वा प्राप्स्यसि स्वर्गं जित्वा व भोक्ष्यसे महीं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः। सुखदुःखे समकृत्वा लाभालाभो जयाजयो ततो युद्धाय युज्यस्व नैवं पापम् अवाप्स्यसि। एष तेर्भिहितसङ्ख्ये बुद्धिर्योगे त्व इमं शृणु बुद्ध्या युक्तो याय पार्थ कर्मबन्धं प्रहस्यसि। नेहाभिक्रमनाशो अस्ति प्रत्यवायो न विद्यते स्वल्पमपि यस्य धर्मस्य त्रायते महतो भयात्। व्यवसायात्मिका बुद्धिरेके हि कुरुनन्दन बहुशाखाः अनन्तस् बुद्धयो अव्यवसायिनां।
यमिमं पुष्पितां वाचं प्रवदन्ति अविपश्चितः वेदवादरतः पार्थनान्यादस्तीति वादिनः कामात्मनः स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया पाहृतचेतसां व्यवसायात्मिका बुद्धिर्समाधो न विधीयते। त्रैगुण्यविषया वेदनिस्त्रैगुण्यभवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। कर्माणि एव अधिकारस्ते म फलेषु कदाचन म कर्मफलहेतुर्भुर्म ते सङ्गोऽस्तु अकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्धया सिद्ध्यो समो भूत्वा समत्वं योग उच्यते। दूरेण है अवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्य कर्पणः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्मात् योगाय युज्यस्व योगः कर्मसु कौशलं कर्मजं बुद्धिं युक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ता पदं गच्छन्ति अनामयं यदा ते मोहकलिलं बुद्धिर्व्यतितिरिष्यति तदा गन्तासि निर्वेदं श्रोतवस्य श्रुतस्य च श्रुति विपरीतपन्ना ते यदा स्थास्यति निश्चल समाधावचला बुद्धिस्तदा योगम् अवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाष्य समाधिस्थस्य केशव स्थितधिः किं प्रभासेत किमासीत व्रजेत किं। श्रीभगवानुवाच प्रजाहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मनीय आत्मतुष्ट आत्मना तुष्ट एवात्मना तुष्ट स्थितप्रज्ञास्तदा उच्यते। दुःखेषु अनुद्विग्नमनः सुखेषु विगतः स्प्रिय वीतरागभय क्रोधस्थितधीर् मुनिरुच्यते। यः सर्वत्राणाभिस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दति नादेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कूर्मो अंगानि एव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्ज्यं रसोऽपि यस्य परं दृष्ट्वा निवर्तते। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चित इन्द्रियाणि परमार्थीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्तासीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसां सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामन् कामात् क्रोधभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। रागद्वेषविमुक्तस्तौ तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति। प्रसादे सर्वदुःखानां हनिरस्योपजायते प्रसन्नचेतसो हयाशु बुद्धिपर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य न च युक्तस्य भावना न च भावयतः शान्तिरशान्तस्य कुतः सुखम्। इन्द्रियाणां हि चरतां यन्मनो अनुविधीयते तद् अस्य हरति प्रज्ञां वायुर्नावम् इवाम्भसि। तस्माद् यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। यनिशा सर्वभूतानां तस्य जागृति संयमी यस्यां जागृति भूतानि स निशा पश्यतो मुने। आपूर्यमाणम् अचलं प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामयं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी। विहाय कामान् यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति। एष ब्रह्मी स्थितिः पार्थ नयनं प्राप्य विमुह्यति स्थित्वस्यम् अन्तकाले अपि ब्रह्म निर्वाणमरिच्छति। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। श्रील प्रभुपाद की जय। श्रील गुरुदेव की जय। चैप्टर 3 कर्मयोग। श्रील प्रभुपाद की जय। श्रील गुरुदेव की जय। अर्जुन उवाच जायसी चेत कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्म घोरे मां नियोज्यसि केशव। व्यामिश्रेणैव वाक्येण बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहम् आप्नुयम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पूर्वप्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्माणाम् अनारम्भान् नैष्कर्म्यं पुरुषो अश्नुते न च संन्यासनादेव सिद्धिं समाधिगच्छति। न हि कश्चित् क्षाणम् अपि जातु तिष्ठति कर्मकृत् अकर्मकृत् कार्यते हि हये अवशः कर्म सर्वशः प्रकृतिजैर्गुणे। कर्मेन्द्रियाणि संयम्य य अस्ते मनसः स्मरान् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्त्वेन्द्रियाणि मनसः नियम्यारभते अर्जुन कर्मेन्द्रियः कर्मयोगम् असक्तः स विशिष्यते। नियतां कुरु कर्म त्वं कर्मज्यायो हये अकर्मणः शरीर यत्रापि च ते न प्रसिद्ध्येद कर्मणः। यज्ञार्थात् कर्मणो अन्यत्र लोकोऽयं कर्मबन्धनः तद् अर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। सह यज्ञः प्रजा सृष्ट्वा पुरोवाच प्रजापति अनेन प्रसविष्यध्वम् एषो वो अस्त्व इष्टकामधुक्।
देवान् भावयात्तानेन ते देव भावयन्तु वः परस्परं भावयन्तः श्रेयः परम् अवाप्स्यथ। इष्टान् भोगान् हि वो देव दास्यन्ते यज्ञभावितः तैर्दत्तान् अप्रदायेभ्यो यो भुङ्क्तेस्तेन एव स यज्ञात् शिष्टाशिनः शान्तो मुच्यन्ते सर्वकिल्बिष भुञ्चन्ते ते अघं पाप ये पचन्ति आत्मकारणात् तन्नाद् भवन्ति भूतानि परजन्यादन्न संभव यज्ञात् भवति परजन्यो यज्ञात् कर्म समुद्भव कर्म ब्रह्मोद्भवं विधि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयातिह यः आघायुरिन्द्रियारामो मोघं पार्थ सजीवति यस्त्व आत्मरतिरेव स्यादात्मतृप्तश्च मानव आत्मनि एव च सन्तुष्ट तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो न कृतेन नेह कश्चन न चास्य सर्वभूतेषु कश्चित् अर्थव्यपाश्रयः तस्माद् असक्तः सततं कार्यं कर्म समाचर असक्तो हि आचरन् कर्म परम् आपनोति पुरुषः कर्मणैव हि संसिद्धिम् अस्थितजनकादयः लोकसङ्ग्रहम् एवापि सम्पश्यं कर्तुमर्हसि यद्यदाचरति श्रेष्ठस्तत्तदेव तरो जनः स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थस्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि हय अहं न वर्तेयं जातु कर्मणि अतीन्द्रितः मम वर्तमानुवर्तन्ते मनुष्यः पार्थ सर्वशः उत्सीदेयुरिमे लोक न कुर्यं कर्म चेदहं शङ्करस्य च कर्तस्याम् उपहन्यम् इमः प्रजः सक्तः कर्माणि अविद्वांसो यथा कुर्वन्ति भारत कुर्वाद् विद्वांस्तथा सक्ताश्च कीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदं जनयेद् अज्ञानं कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तसमाचरन् प्रकृतेः क्रियमाणानि गुणः कर्माणि सर्वशः अहङ्कारी विमूढात्मकर्ताहमिति मन्यते तत्त्ववेत्तु महाबाहो गुणकर्म विभागयोः गुणगुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढः सज्जन्ते गुणकर्मषु तान् कृत्स्नविदो मंदान् कृत्स्नविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यासाध्यात्मचेतस निरासी निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मे मतम् इदं नित्यम् अनुतिष्ठन्ति मानवः श्रद्धावन्तो अनायुसूयन्तो मुच्यन्ते ते अपि कर्मभिः ये त्वे एतद् अभ्यासूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विधिनष्टान् अचेतस सदृशां चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यसि इन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशम् आगच्छेत् तौह अस्य परिपन्थिनो श्रेयान् स्वधर्मो विगुणः परधर्मात् स्व अनुतिष्ठात् स्वधर्मे निधनं श्रेयः परधर्मो भयावह अर्जुन उवाच केन प्रयुक्तो अयं पापं चरति पुरुषः अनिच्छमपि वार्ष्णेयबलाद् इयो नियोजितः श्रीभगवान् उवाच कामेश क्रोधेश रजोगुणसमुद्भवः महाशनो महापाप्मविधिः एनं ह इव वैरिणां धूमेनावृत्ति यथा दृशो मलेन च यथोल्पेनावृतो गर्भस्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणः कामरूपेण कौन्तेय दुष्पुरेणानलेन च इन्द्रियाणि मनोबुद्धिर् अस्याधिष्ठानमुच्यते एतैर्विमोहति एष ज्ञानम् आवृत्य देहिनां तस्माद् त्वाम् इन्द्रियाणि आदौ नियम्य भरतर्षभ पाप्मानं प्रजहिहयेनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराणि आहुरिन्द्रियेभ्यः परं मनः मनस्तु परं बुद्धिर्यो बुद्धेः परतस्तु सः एवं बुद्धेः परं भूत्वा संस्तभ्यात्मानमात्मनः जाहि शत्रुं महाबाहो कामरूपं दुरासदम्। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। श्रील प्रभुपाद की जय। श्रील गुरुदेव की जय। चैप्टर 4 ट्रांसेंडेंटल नॉलेज। श्री भगवान् उवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान् मानवे प्राह मनुरीक्ष्यवाके अब्रुवीत् एवं परम्परा प्राप्तम् इमं राजऋषियो विदुः स काले नेहमतः योगनष्टः परन्तप स एवायं मया ते अद्य योगः प्रोक्तः पुरातनभक्तो असि मे सखा चेति रहस्येतमुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथम् एतद् विजानीयां त्वम् आदौ प्रोक्तवानिति। श्रीभगवान् उवाच बहूनि मे व्यतीतानि जन्मानि तव च अर्जुन तानि अहं वेद सर्वाणि न त्वां वेत्थ परन्तप अजोऽपि सन् अव्ययात्मभूतानाम् ईश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवामि आत्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च मे दिव्यमेवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नायति मामेति स्वर्जुन। वीतराग भय क्रोध
मन्मया मामुपाश्रितः बहवो ज्ञानतपसा पूतमद्भावमागतः ये यथा मां प्रपद्यन्ते तांस्तथैव भजामि अहं मां वर्तमानुवर्तन्ते मनुष्य पार्थ सर्वश काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवत क्षिप्रं हि मनुष्यं लोके सिद्धिर्भवति कर्मज चतुर्वर्ण्यं मया सृष्टं गुणकर्मविभागस तस्य कर्तारमपि मां विधि अकर्तारमव्ययं न मां कर्माणि लिम्पन्ति न मे कर्मफलस्प्रियः इति मां यो अभिजानाति कर्माद्भिर्न सपद्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वां पूर्वतरं कृतं किं कर्म किम् अकर्मेति कवयो अपि अत्र मोहिता तत्ते कर्म प्रवक्ष्यामि यद्ज्ञात्वा मोक्ष्यसे अशुभात् कर्मणो ह्यपि बोधव्यं च विकर्मण अकर्मणश्च बोधव्यं गहना कर्मणो गतिः कर्मणि अकर्म यः पश्येदकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्न कर्मकृत् यस्य सर्वे समारम्भः कामसङ्कल्पवर्जितः ज्ञानाग्निदग्धकर्माणां तम् आहुः पण्डितं बुधः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्माणि अभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यतचित्तात्मा त्यक्त्वा सर्वपरिग्रहः शरीरं केवलं कर्म कुर्वं नाप्नोति किल्बिषं यदृच्छालाभः सन्तुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धौ असिद्धौ च कृत्वापि न निबध्यते गतासङ्गस्य मुक्तस्य ज्ञानावस्थितचेतस ज्ञानायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महाविर्ब्रह्माग्नो ब्रह्मणः हुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवमेव अपरे यज्ञं योगिनः पर्युपासते ब्रह्माग्नो अपरे यज्ञेनैवोपजुह्वति श्रोत्रादीनीन्द्रियाणि अन्ये संयमाग्निजुह्वति शब्दादीन विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वेणीन्द्रियाणि कर्माणि प्राणकर्माणि चापरे आत्मसंयम ये योगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञस्तपोयज्ञयोगयज्ञस्तथा परे स्वाध्यायज्ञानयज्ञश्च यतः संसीतव्रताः अपने जुह्वति प्राणं प्राणे अपनं तथा परे प्राणापानगतिरुत्वा प्राणायां परायणः अपरे नियताहार प्राणं प्राणेषु जुह्वति सर्वे अपि एते यज्ञो विदो यज्ञक्षपति कल्मषः यज्ञशिष्टामृतो भुजो यान्ति ब्रह्म सनातनं नायं लोकोऽस्ति अयज्ञस्य कुतो अन्यः कुरु सत्तमः एवं बहुविधः यज्ञ विततः ब्रह्मणो मुखे कर्मजान् विधितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञ परन्तप सर्वान् कर्माखिलां पार्थ ज्ञाने परिसमाप्यते तद्विधि प्रणिपातेन परिप्रश्नेन सेवयोपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यद्ज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतानि अशेषानि द्रक्ष्यसि आत्मनो अथो मयि अपि चेद् असि पापेभ्यो सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथेधांसि समिद्धो अग्निर्भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्पर सम्यतेन्द्रिय ज्ञानं लब्ध्वा परं शान्तिम् अचिरेणाधिगच्छति अज्ञश्चाश्रद्धधानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणां ज्ञानसञ्चिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नाति धनञ्जय तस्मादज्ञानसम्भूतं हृत्स्थं ज्ञानासीनात्मनः चित्वैनं संशयं योगम् अतिष्ठोत्तिष्ठ भारत हरे कृष्ण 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 हरे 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 राम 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 हरे हरे श्रील प्रभुपाद की श्लोक गुरुदेव की चैप्टर 5 कर्म योग इन एक्शन इन कृष्ण कॉन्शियसनेस अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च संशसि यत् श्रेयैतयोरेकं तन्मे ब्रूहि सुनिश्चितं श्रीभगवानुवाच संन्यासकर्मयोगश्च निःश्रेयस्य करावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते संख्ययोगो पृथक् बालः प्रवदन्ति न पण्डितः एकम् अपि आस्थितः सम्यक् उभयोर्विन्दते फलम् यत् संख्यः प्रपद्यते स्थानं तद् योगैरपि गम्यते एकं संख्यं च योगं च यः पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखम् आप्तुम् अयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रिय सर्वभूतात्मभूतात्मा कुर्वाणपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यान् शृण्वान् स्पृशान् जिघ्रान् अश्नान् गच्छान् स्वपन् श्वसान्
प्रलपन् विसृजान् गृह्णान् उन्मिषान् निमिषानपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मणि अधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रम् इवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वा आत्मशुद्धये युक्तः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् अयुक्तः कामकारेण फले शक्तो निपत्यते सर्वकर्माणि मनसा सन्न्यासाति अस्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वान्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभु न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नादते कस्यचित् पापं न चैव सुकृतं विभु अज्ञानेनैवृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु यद् अज्ञानं येषं नाशितम् आत्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तद् आत्मानस्तन्निष्ठास्तत्परायणः गच्छन्ति अपुनरप्रवृत्तं ज्ञाननिर्धूतकल्मषः विद्याविनयसम्पन्ने ब्रह्मणे गाविहस्तिनि शुनि चैव स्वपके च पण्डितः समदर्शिन इहैव त्यजीतः सर्गो येषां सम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थितः न परिहृष्येत प्रियं प्राप्य न उद्विजेत प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेव असक्तात्मा विन्दाति आत्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखम् अक्षयम् अश्नुते ये हि संस्पर्शया भोगा दुःखयोनया एव ते आदि अन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः शोद्धुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः यो अन्तः सुखो अन्तरारामस्तथान्तरज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतो अधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषच्छिन्नद्विध यथात्मानं सर्वभूतहिते रथः कामक्रोधविमुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनं संस्पृशान् कृत्वा बहिर्बाह्यां चक्षु चैवान्तरे द्रुः प्राणापानो समौ कृत्वा नाशाभयान्तरचारिणो यतेन्द्रियमनोबुद्धिर्मुनिर्मोक्षपरायणः विगतेच्छ भयक्रोधो यः सदा मुक्त एव सः भोक्तारां यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। श्रील प्रभुपाद की जय, श्रील गुरुदेव की जय। चैप्टर 6 ध्यान योग। श्री भगवानुवाच अनाश्रितः कर्मफलान् कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निराग्निर्न चाक्रियः यन्सन्न्यासमिति प्राहुर्योगं तं विधि पाण्डव नो हय असन्न्यस्तसङ्कल्पो योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्म कारणम् उच्यते योगारूढस्य तस्यैव समः कारणमुच्यते यदा हि नेन्द्रियार्थेषु न कर्मास् अनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदुच्यते उदारेदात्मनात्मानं नात्मानम् अवसादयेत् आत्मैव हि आत्मनो बन्धुरात्मैव रिपुरात्मनः बन्धुरात्मनास्तस्य येनात्मैवात्मनः जितः अनात्मनास्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानपमानयोः ज्ञानविज्ञानतृप्तात्मकुतस्तु विचितेन्द्रिय युक्त इति उच्यते योगी समलोस्त्रास्मकञ्चनः सुहृन्मित्रारि उदासीन मध्यस्थद्वेषबन्धुषु साधुषु अपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जत सततम् आत्मानां रहसि स्थितम् एककी यतचित्तात्मा निरासीर अपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरम् आसनम् आत्मनः नाति उच्छ्रितां नाति नीचां चिलाजीन कुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्याद् योगम् आत्मविशुद्धये समं काय शिरोग्रीवं धारयान् अचलं स्थिरम् असम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयान्
प्रसन्नात्मा विगतभिर्ब्रह्मचारी व्रते स्थितः मनः संयम्य मच्चित्तो युक्तासीत् मत्परः युञ्जानेवां सौदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमं मत्संस्थम् अधिगच्छति नयति अश्नतस्तु योगोऽस्ति न चैकान्तम् अनश्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव च अर्जुन युक्ताहारविहारस्य युक्तचेतसकर्मसु युक्तस्वप्ना आवबोधस्य योगो भवति दुःखः यदा विनीयतां चित्ताम् आत्मनि एव अवतिष्ठति निष्क्रियः सर्वकामेभ्यो युक्त इति उच्यते तदा यथा दीपो निवता अस्थो नेङ्गते सोपमा स्मृता योगिनो यत चित्तस्य युञ्जतो योगमात्मनः यत्रोपरमते चित्तं निरूढं योगसेवया यत्र चैवात्मनात्मानं पश्यन् आत्मनि तुष्यति सुखम् आत्यन्तिकं यत् बुद्धिग्राह्यमतीन्द्रियं वेति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा च परं लाभं मन्यते नादिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचुल्यते तं विद्या दुःखसंयोगवियोगं योगसंज्ञितं स निश्चयेन योक्तव्यो योगनिर्वाणचेतससङ्कल्पप्रभवां कामस्त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैरुपरमेत् बुद्ध्या धृतिगृतया आत्मसंस्थापं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो निश्चलति मनश्चञ्चलमस्थिरं ततस्ततो नियम्येतादात्मनि एव वशं नयेत् प्रशान्तमनसां हयेनां योगिनां सुखमुत्तममुपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जानेवां सदात्मानं योगी विगतकल्मषसुखेन ब्रह्मसंस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थम् आत्मानं सर्वभूतानि चात्मनि क्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजति एकात्वम् आस्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति यो अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच स यो अयं योगस्त्वया प्रोक्तः समयेन मधुसूदन एतस्याहं न प्रणश्यामि चञ्चलात्वात् स्थितं स्थिरं चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढं तस्याहं निगृणं मन्ये वायुरिव सुदुष्करं श्रीभगवानुवाच असंशयं महाबाहो मनोर्दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते आत्मना योगो दुष्प्राप इति मे मतिः वस्यात्मना तु यतता शक्यो अवाप्तुम् उपायतः अर्जुन उवाच अयति श्रद्धयोपेतो योगाच्चलितमानस अप्राप्य योगसंसिद्धिं कामगतिं कृष्ण गच्छति कच्छिन्नो भय विभ्रष्टश्चिन्नाभ्रम इव नश्यति अप्रतिष्ठो महाबाहु विमूढब्रह्मणः प्रति एतन्मे संशयं कृष्ण चेतुम् अर्हसि अशेषतः त्वदन्यः संशयस्य चेतन्न हय उपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तत गच्छति प्राप्य पुण्यकृतं लोकान् उषित्वा शाश्वती समः शुचीनां श्रीमतां गेहे योगभ्रष्टो अभिजायते अथवा योगिनामेव कुले भवति धीमताम् एताद्दुर्लभतरं लोके जन्म यद् ईदृशं तत्र तं बुद्धिसंयोगं लभते पूर्वदेहिकं यतते च ततो भूयः संसिद्धो कुरुनन्दनः पूर्वाभ्यासेन तेनैव ह्रियते हय अवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतामानस्तु योगी संशुद्ध किल्बिष अनेकजन्म संसिद्धिस्ततो याति परां गतिं तपस्विभ्यो अधिको योगी ज्ञानिभ्यो अपि मतो अधिकः कर्मिभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेरन्तरात्मनः श्रद्धावान् भजते यो मां स मे युक्ततमो मतः हरे कृष्ण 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 हरे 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 राम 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 हरे हरे श्रील प्रभुपाद की जय श्रील गुरुदेव की Chapter 7 Knowledge of the Absolute Shri Bhagavan Uvacha Mayyasaktamana Partha Yogam Yunjan Madashreya Asamshayan Samagram Mam Yatha Gyasyasi Tat Shrinu Jnanam Te Aham Savigyanam Idam Vakshyami Asheshata Yad Gyatva Nehi Abhuyo Anyad Gyatvam ज्ञातव्यम अवशिष्यते मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धे यतताम् अपि सिद्धानां कश्चित् मां वेति तत्त्वतः भूमिरपो अनलो वायु खं मनो बुद्धिरेव च अहङ्कार इति येयां भिन्न प्रकृतिरष्टतः
अपरेयमितस्त्वन्यं प्रकृतिं विधि मे परां जीवभूतं महाबाहो ययेदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीति उपधारय अहं कृत्स्नस्य जगतः प्रभवः परप्रलयस्तथा मतः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वान् इदं प्रोतं सूत्रे मणिगण इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्यः प्रणवः सर्ववेदेषु शब्दः क्षेपुरुषं नृषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विधि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धभूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजसस्तमसश्च ये मत्त एवेति तान् विधि न त्वहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैर् एभिः सर्वम् इदं जगत् मोहितं नाभिजानाति मामेभ्यः परम् अव्ययम् देवी है एष गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढ प्रपद्यन्ते नराधमा मया माययापाहृतज्ञानासुरं भावमाश्रित चतुर्विधा भजन्ते मां जनाः सुकृतिनो अर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनो अत्यार्थम् अहं स चे मम प्रियः उदारयः सर्व एवेते ज्ञानी आत्म एव मे मताम् आस्थितः स हि युक्तात्मा मम एवानुत्तमं गतिम् बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवं सर्वमिति स महात्मा दुर्लभः कामस्तेस्थिरहृते ज्ञान प्रपद्यन्ते अन्यदेवता तं नियम्यम् आस्थाय प्रकृत्या नियतः स्वया यो यां तनुं भुक्तः श्रद्धयार्चितुम् इच्छति तस्याचलं श्रद्धां तम् एव विदधाम्यहं स तया श्रद्धया युक्ता तस्याराधनम् ईहते लभते च ततः कामं मयैव विहितं हितान् अन्तवन्त तु फलं तेषां तद्भवति अल्पमेधसां देवान् देव यजो यान्ति मद्भक्त यान्ति मामपि अव्यक्तां व्यक्तिम् आपन्नं मन्यते माम् अबुद्धयः परं भावम् अजानन्तो मामव्ययाम् अनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समवृत मूढो अयं नाभिजानन्तो लोकोऽयम् अजम् अव्ययम् वेदाहं समतीतानि वर्तमानानि च अर्जुन भविष्यानि च भूतानि माम तु वेद न कश्चन इच्छा द्वेष समुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहन सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं न जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्त भजन्ते माम दृढव्रतः जरामरणमोक्षये माम् आश्रित्य यतन्ति ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलं साधिभूतादिदेवं मां साधियज्ञं च ये विदुः प्रयाणकाले अपि च मां ते विदुर्युक्तचेतस हरे कृष्ण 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 हरे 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 राम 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 हरे हरे चैप्टर 8 अटेनिंग द सुप्रीम अर्जुन उवाच किं तद्ब्रह्म किमध्यात्म किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं को अत्र देहे अस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयो असि नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावो आत्मम् उच्यते भूतो भावो धव करो विसर्गः कर्म संज्ञितः अधिभूतं क्षरो भावः पुरुष चादिदैवतम् अधियज्ञो अहम् एवात्र देहे देहाभृताम्बर अंतकाले च मामेव स्मरन् भुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्ति अत्र संशयः यं वापि स्मरन् भावं त्यजते अन्ते कलेवरं तं तमेवेति कौन्तेय सदा तद्भावभावित तस्मात् सर्वेषु कालेषु मामनुस्मर युद्ध च मय्यार्पितमनो बुद्धिर्मामेवैष्यसि असंशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिन परमं पुरुषं दिव्यं यान्ति पार्थानुचिन्तयन् कविं पुराणम् अनुशासितारम् अनोरणीयं शम् अनुस्मरेद्यः सर्वस्य धातरमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसा चलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणम् अवेश्य सम्यक् स तं परं पुरुषम् उपैति दिव्यम्
यद् अक्षरं वेदो विद्वदन्ति विशन्ति यततो वीतरागः यद् इच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये। सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्धनि अध्यात्मनः प्राणम् आस्थितो योगधारणम् ओमिति एकाक्षरं ब्रह्म व्याहरन् माम् अनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यचेतः सततं यो मां स्मरति नित्यसः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयं शाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गतः आब्रह्मभुवनाल्लोकः पुनरावृत्तिनो अर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद् ब्रह्मणो विदु रात्रिं युगसहस्रान्तं ते अहोरात्रो विदो जनः अव्यक्तादव्यक्तयः सर्वः प्रभवन्ति अहर आगमे रात्रि आगमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते रात्रि आगमे वशः पार्थ प्रभवति अहर आगमे परस्तस्मात् भावो अन्यो अव्यक्तो अव्यक्तात् सनातनः यः स सर्वेषु भूतेषु न स्यात्सु न विनश्यति अव्यक्तो अक्षर इति उक्तस्तम् आहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धामं परमं मम पुरुषः स परः पार्थ भक्त्या लाभश्च अनन्यया यस्यान्तः स्थानि भूतानि येन सर्वम् इदं ततं यत्र काले च अनावृतम् आवृतं चैव योगिनः प्रयातयान्ति तं कालं वक्ष्यामि भारतर्षभः अग्निर्ज्योतिरः शुक्लः सन्मास उत्तरायणं तत्र प्रयात गच्छन्ति ब्रह्म विदो जनः धूमो रात्रिस्तथा कृष्णः सन्मास दक्षिणायनं तत्र चन्द्रामसां ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णे गतिः एते जगतः शाश्वते मते एकया यति अनावृत्तम् अनयया वर्तते पुनः नैति श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तः भवार्जुन वेदेषु यज्ञेषु तपसु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। Chapter 9 The Most Confidential Knowledge Shri Bhagavan Uvacha इदं तु ते गुह्यतमं प्रवक्ष्यामि अनुसूय विज्ञानं विज्ञानसहितं यद्ज्ञात्वा मोक्षस्य अशुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षवागमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धधानपुरुषः धर्मयस्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि मया ततम् इदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेषु अवस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरं भूतभृन्न च भूतोऽस्तु मामात्मा भूतभावनः यथाकाशे स्थितो नित्यं वायुः सर्वत्र गोमः तथा सर्वाणि भूतानि मत्स्थानीति उपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामेकां कल्पक्षये पुनस्तानि कल्पादो विसृजामि अहं प्रकृतिं स्वाम् अवस्थभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवश्यं प्रकृतेर्वशात् न च मां तानि कर्माणि निबध्नाति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिसूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरं मोघसमोघकर्माणो मोघज्ञानविचेतसः राक्षसीम् आसुरीं चैव प्रकृतिं मोहिनीं श्रितः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रितः भजन्ते अनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रतः नमस्यन्तश्च मां भक्त्या नित्ययुक्तौ उपासते ज्ञानयज्ञेन चापि अन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं कर्तुरहं यज्ञः स्वाधायं स्वधाहम् अहम् औषधं मन्त्रोऽहम् एवाच्यम् अहम् अग्निरहं हुतं पिताहम् अस्य जगतो माता धाता पितामहः वेद्यं पवित्रम् ओंकार ऋक्साम यजुरेव च गतिर्भर्ता प्रभुः साक्षी निर्वासः शरणं सुहृत् प्रभवः प्रलयः स्थानं निधानं बीजमव्ययं तपामि अहं वर्षं निगृह्णामि उत्सृजामि च अमृतं चैव मृत्युश्च सद् असच्चाहम् अर्जुन त्रैविद्य मां सोमपः पूतपापयज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यम् आसद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षिणे पुण्यमर्त्यलोकं विशन्ति एवं त्रैधर्म्यम् अनुप्रपन्ना गतागतं कामकामा लभन्ते।
अनन्यश्चिन्तयन्तो मां ये जन्यपर्युपासते तेषां नित्याभियुक्तानां योगक्षेमे वहाम्यहं। ये अपि अन्यदेवता भक्ता यजन्ते श्रद्धयान्विता ते अपि मामेव कौन्तेय यजन्ति अविधिपूर्वकम्। अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु माम् जानन्ति तत्त्वेनातश्चावन्ति ते। यन्ति देवव्रतान् देवान् पितॄन् यान्ति पितृव्रता भूतानि यान्ति भूतेज्य यान्ति मध्याजिनो अपि मां। पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्ति उपाहृत्यमश्नामि प्रयतात्मनः। यत्करोषि यदाश्नोषि यज्जुहोषि ददासि यद् तपस्यासि कौन्तेय तत्कुरुष्व मदर्पणम्। शुभाशुभफलम् एवं मोक्ष्यसे कर्मबन्धनं संन्यासयोगयुक्तात्मविमुक्तो माम् उपेष्यसि। समोऽहं सर्वभूतेषु न मे द्वेषो अस्ति न प्रिय। ये भजन्ति तु मां भक्त्या मयि तेषु चापि अहम्। अपि चेत् सुदुराचारो भजते मामनन्यभक् साधुरेव समन्तव्य सम्यग् व्यवसितोऽपि यः हि सः क्षिप्रं भवति धर्मात्मा शाश्वतचान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्त्या प्रणश्यति। मामी पार्थ व्यपाश्रित्य ये अपि स्युपापयोनिनः स्त्रियवैश्यस्तथा शूद्रास्ते अपि यान्ति परां गतिं। किं पुनर्ब्रह्मणः पुण्यभक्तराजऋष्यस्ततः अनित्यमसुखं लोकमिमं प्राप्य भजस्व मां। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्तैवम् आत्मानां मत्परायण। हरे कृष्ण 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 हरे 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 राम राम हरे हरे। श्रील प्रभुपाद की जय। श्रील गुरुदेव की जय। चैप्टर 10 द ऑपुलेंस ऑफ द एब्सोल्यूट। श्रील प्रभुपाद की जय। श्रील गुरुदेव की जय। श्री भगवानुवाच भूय एव महाबाहु शृणु मे परमं वच यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यय। न मे विदुसुरगणः प्रभवं न महर्षि अहम् आदिर्हि देवानां महर्षीणां च सर्वशः। यो मामजम् अनादिं च वेति लोकमहेश्वरमसम्मूढ च मर्त्येषु सर्वपापैः प्रमुच्यते। बुद्धिर्ज्ञानम् असम्मोहः क्षमा सत्यं दमः समः सुखं दुःखं भावो अभावो भयं च अभयम् एव च अहिंसा समता तुष्टिस्तपोदानं यशो अयशः भवन्ति भावभूतानां मत एव पृथग्विधः। महर्षयः सप्त पूर्वे चत्वारो मनवस्ततः मद्भावमनसा जात येषां लोकः इमः प्रजः। एतां विभूतिं योगं च मम यो वेति तत्त्वतः सोऽविकल्पेन योगेन युज्यते नात्र संशयः। अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधभावः समन्वितः। मच्चित्तं मद्गतप्राणबोधयन्तः परस्परं कथन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन माम् उपयान्ति ते। तेषाम् एवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयामि आत्मभावस्तो ज्ञानदीपेन भास्वतः। अर्जुन उवाच परं ब्रह्म परं धामं पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यमादिदेवं अजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षिर्नादस्तथा आसीतो देवलो व्यासो स्वयं च एव ब्रवीषि मे। सर्वमेतद्धृतं मन्ये यन्मां वदसि केशव न हि ते भगवान् व्यक्तिं विदुर्देव न दानवः। स्वयम् एव आत्मनात्मानं वेत्थ त्वं पुरुषोत्तम भूतभावान् भूतेषु देवदेव जगत्पते। वक्तुमर्हसि अशेषेण दिव्यः आत्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां स्वां वाप्य तिष्ठसि। कथं विद्याम् अहं योगीं स्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्यो असि भगवान् मया। विस्तारेणात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिर्हि शृण्वतो नास्ति मे अमृताम्। श्रीभगवानुवाच हान्त ते कथयिष्यामि दिव्यः आत्मविभूतयः प्रधान्यतः कुरु श्रेष्ठ नास्ति अन्तो विस्तरस्य मे। अहम् आत्मगुडाकेश सर्वभूतशय स्थितः अहम् आदिश्च मध्यं च भूतानाम् अन्त एव च। आदित्यानामहं विष्णुर्ज्योतिषां रविरंशुमन् मारीचिर्मारुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः। इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषु यक्षरक्षणां वासूनां पवकश्चास्मि मेरु शिखरीणामहं। पुरोधाशां च मुख्यं मां विधि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः। महर्षीणां भृगुरहं गिरामस्मि एकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः। अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः। उच्चैश्रवसम् अश्वानां विधि माम् अमृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम्।
अहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्प सर्पाणाम् अस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसाम् अहं पितॄणाम् अर्यमा चास्मि यमः संयताम् अहं प्रह्लादश्चास्मि दैत्यानां कलयतामहं मृगाणां च मृगेन्द्रो अहं वैनतेयश्च पक्षिणां पावनः पावताम् अस्मि रामः शास्त्रभृताम् अहं झाषाणां मकरश्चास्मि श्रोतसाम् अस्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्यानां वादः प्रवदतामहम् अक्षराणाम् अकरो अस्मि द्वन्द्वः समासिकस्य च अहम् एवाक्षयः कालो धाताहं विश्वतामुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यतां कृतिः श्रीर्वाक् च नारीणां स्मृतिर्मेधा धृतिः क्षमा बृहत् साम तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्वतामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जय मुनीनामपि अहं व्यासः कवीनाम् उशनः कवि दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहम् अर्जुन न तद् अस्ति विना यत् स्यान् मया भूतं चराचरं नान्तो अस्ति मम दिव्यानां विभूतीनां परन्तप एष तुदेशतः प्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितम् एव वा तत्तदेव अवगच्छ त्वां मम तेजो अंशसम्भवम् अथवा बहुनैतेन किं ज्ञातेन तव अर्जुन विस्तभ्याहम् इदं कृत्स्नम् एकांशेन स्थितो जगत् हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। श्रील प्रभुपाद की जय। श्रील गुरुदेव की जय। चैप्टर 11 द यूनिवर्सल फॉर्म। अर्जुन उवाच मदनुग्रहाय परमं गुह्यम् अध्यात्मसंज्ञितं यत् त्वयोक्तं वचस्तेन मोहो अयं विगतो मम भवाप्ययो हि भूतानां श्रुतो विस्तरसो मया त्वत्तः कमलपत्राक्ष महात्म्यम् अपि चाव्ययम् एवम् एतद् यथार्थ त्वाम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपमीश्वरं पुरुषोत्तम मन्यसे यदि तच्चाक्यं मया द्रष्टुम् इति प्रभु योगेश्वर ततो मे त्वां दर्शयात्मानम् अव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशो अथ सहस्रशः नानाविधानि दिव्यानि नानावर्णकृतानि च पश्यादित्यान् वसून् रुद्रान् अश्विनो मारुतस्तथा बाहूनि अदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्थितं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्यद्रष्टुमिच्छसि न तु मां साक्ष्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षु पश्य मे योगमैश्वरम्। सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरि दर्शयम् आश पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधां दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवमनन्तं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेद्युगापाद् उत्थित यदि भासदर्शी स यद् भाषस्तस्य महात्मनः तत्रैकस्ततं जगत्कृत्स्नं प्रविभक्तम् अनेकधा अपश्याद देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टो हृष्टरोम धनञ्जय प्रणम्य शिरसा देवं कृताञ्जलिरभ्यासत। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्मणाम् ईशं कमलासनस्थं ऋषींश्च सर्वान् उरगांश्च दिव्यान् अनेकबहुत्रवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपं कीर्तीनां गणिनां चक्रिणां च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वं दुर्निक्षतां समन्ताद् दीप्तानालर्कद्युतिम् अप्रमेयं
त्वम् अक्षरं परमं वेदितव्यं त्वम् अस्य विश्वस्य परं निधानं त्वम् अव्ययः शाश्वतः धर्मगुप्तः सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुतस्य वक्त्रं स्वतेजसा विश्वम् इदं तपन्तं पृथिव्योरिदम् अन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वे दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्याथितं महात्मन् आमिहि त्वां सुरसङ्गविशन्ति केचिद्भीतप्राञ्जलयो गृह्णन्ति स्वास्तीति उक्त्वा महर्षि सिद्धसङ्गस्तुवन्ति त्वां स्तुतिभिः पुक्षलाभिः रुद्रादित्यवसवो ये च साध्य विश्वे अश्विनो मारुतश्च चोस्मपाश्च गन्धर्व यक्षासुरसिद्धसङ्गः वीक्षन्ते त्वां विस्मितश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहु बहुबहुरपादं बहुधरं बहुदंस्त्रकरालं दृष्ट्वा प्रव्यथितस्तथाहं नाभयस्पृशां दीप्ताम् अनेकवर्णं व्यक्तानां दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्याथितान्तरात्मा धृतिं न विन्दामि समं च विष्णु दंस्त्रकरालानि च ते मुखानि दृष्ट्वैव करालानि सन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास आमि च त्वां धृतराष्ट्रस्य पुत्र सर्वे सहैवावनि पालसङ्ग भीष्मो द्रोण सूतपुत्रस्तथा स्मदीयैरपि योधमुख्ये वक्त्राणि ते तवारामान् विशन्ति दंस्त्रकरालानि भयानकानि केचित् विलग्नदशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवो अम्बुवेगसमुद्रम् एवाभिमुखं द्रवन्ति तथा तवामि नरलोकवीर विशन्ति वक्त्राणि अभिविज्वलन्ति यथा प्रदीप्तं ज्वलं पतङ्ग विशन्ति नाशस्य समृद्धवेग तथैव नाशस्य विशन्ति लोकस्तवापि वक्त्राणि समृद्धवेग लेलिह्यस्य ग्रसमानः समन्ताल् लोकान् समग्रान् वदनैर्ज्वलम्भिः तेजोभिरापूर्य जगत्समग्रं भाष्यस्तवोग्रः प्रतपन्ति विष्णु आख्याहि मे को भवान् उग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुम् इच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोका समाहर्तुम् इह प्रवृत्तः ऋते अपि त्वां न भविष्यन्ति सर्वे ये अवस्थिताः प्रति अनिकेषु योध्या तस्मात् त्वाम् उत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष राज्यं समृद्धं मय्येवेते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाची तोरणं च भीष्मं च जयाद्रथं च कर्णं तथान्य अपि योधवीरान् मया हतां स्वां जाहिमा व्यतिष्ठ युध्य स्वचेतासि रणे सपत्नान् सञ्जय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं स गद्गदं भीतः प्रणम्ये अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्य जगत्प्रहृष्यति अनुरज्यते च रक्षयांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घः कस्माच्च तेन नमिरेण महात्मान् गरीयसे ब्रह्मणो अपि यादिकृते कर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सद् असत् तत्परं यत् त्वम् आदिदेवः पुरुषः पुराणस्त्वमस्य विश्वस्य परं निधानं वेतस्य वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपं वायुर्यमो अग्निर्वरुणस्य शाङ्कः प्रजापतिस्त्वां प्रपितामहश्च नमो नमस्ते अस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्ताद् अथ पृष्ठतस्ते नमो अस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततो असि सर्वः
सखेति मत्वा प्रसभं यद् उक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानां तवेदं मया प्रमादात् प्रणयेन वापि यच्चावहासार्थम् असत्कृतोऽसि विहारशय्यासनभोजनेषु एको अथवापि अच्युत तत्समक्षं तत्क्षमये त्वाम् अहम् अप्रमेयम् पितासि लोकस्य चराचरस्य त्वम् अस्य पूज्यस्य च गुरुर्गरीयान् न त्वत् समोऽस्ति अभ्यादिका कुतो अन्यो लोकत्रये अपि अप्रतिमा प्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वम् अहम् ईशम् ईद्यं पितेव पुत्रस्य सखेव साख्यु प्रियः प्रियार्हसि देव शोधुम् अदृष्टपूर्वं हृषितो अस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तद् एव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनां गणिनां चक्रहस्तामिच्छामि त्वां द्रष्टुम् अहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितुम् आत्मयोगात् तेजोमयं विश्व अनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वं न वेद यज्ञाध्यायनेन न दानैर्न च क्रियाभिर्न च तपोभिरुग्र एवं रूप शाक्य अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीर म ते व्यथा म च विमूढभावो दृष्ट्वा रूपं घोरमिद्रेण ममेदं व्यपेतभिप्रीतमनः पुनस्त्वं तद् एव मे रूपम् इदं प्रपश्य संजय उवाच इति अर्जुनं वासुदेवस्य तथोक्त्वा स्वकं रूपं दर्शयाम् आस भूय आश्वासयाम् आस च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीम् अस्मि संवृत्तः सचेतः प्रकृतिं गतः श्रीभगवानुवाच सुदूरदर्शम् इदं रूपं दृष्टवान् असि यन्मम देव अपि अस्य रूपस्य नित्यं दर्शनकाङ्क्षिण नाहं वेदैर्न तपसा न दानेन न च इज्जया शाक्य एवं विधो द्रष्टुं दृष्टवान् असि मां यथ भक्त्या त्वनन्याय शक्य अहम् एवं विधो अर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृण्मत्परमो मद्भक्तसङ्गवर्जित निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव हरे कृष्ण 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 हरे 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 राम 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 हरे हरे चैप्टर 12 डिवोशनल सर्विस अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चापि अक्षरमव्यक्तं तेषां के योगवित्तमः श्रीभगवानुवाच मय्यावेशमनो ये मां नित्ययुक्तोपासते श्रद्धया पर्योपेतास्ते मे युक्ततमो तमामतः ये त्वे अक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गामचिन्त्यं च कुतस्थम् अचलमध्रुवं सन्नीयेयां येन्द्रियग्रामं सर्वत्र समबुद्धय ते प्राप्नुवन्ति माम् एव सर्वभूते हिते रतः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्तहि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यास मत्परः अनन्येव योगेण मामध्यायान्त उपासते तेषामहं समुद्धार्थ मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसां मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवशीयस्यसि मय्येव अत ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासे अपि असमर्थो असि मत्कर्म परमो भव मदर्थम् अपि कर्माणि कुर्वान् सिद्धिम् अवाप्स्यसि अथैताद् अपि असक्तो असि कर्तुं मद्योगमाश्रित सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ज्ञानम् अभ्यासात् ज्ञानाद् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागस्त्यागात् शान्तिरनन्तरम् अद्वेष्ट सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कार समदुःखसुखक्षमी संतुष्ट सततं योगी यतात्मा दृढनिश्चयः मय्यार्पितमनो बुद्धिर्यो मद्भक्तः मे प्रियः यस्मान्न उद्विजते लोको लोकान् न उद्विजते च यः हर्षामर्षभयोद्वेगर्मुक्तो यः स च मे प्रियः अनापेक्ष शुचिर्दक्ष उदासीनो गतव्यतः सर्वारम्भपरित्यागी
यो मद्भक्तः समे प्रिय, यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति, शुभाशुभपरित्यागी भक्तिमान् यः समे प्रियः। समः शत्रौ च मित्रे च तथा मानपमानयोः, शीतोष्णसुखदुःखेषु समसङ्गविवर्जिततुल्यनिन्दास्तुतिर्मौनिर्सन्तुष्टो येन केनचित्, अनिकेतः स्थिरमतिर्भक्तिमान् मे प्रियो नरः। ये तु धर्मामृतामेत्रं यथोक्तं पर्युपासते, श्रद्धादान मत्परमभक्तास्तेऽतीव मे प्रियः, अतीव मे प्रिय। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। Chapter 13, The Nature, the Enjoyer and Consciousness. अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद्वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रम् इति अभिधीयते, एतद्यो वेत्ति तं प्राहुर्क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञां चापि मां विधि सर्वक्षेत्रेषु भारत, क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम। तत्क्षेत्रं यच्च यादृक् च यत्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक्, ब्रह्मसूत्रपदैश्चैव हेतुमाद्भिर्विनिश्चितः। महाभूतानि अहङ्कारो बुद्धिरव्यक्तमेव च, इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचरः। इच्छा द्वेष सुखं दुःखं सङ्घातश्चेतना धृति, एतत् क्षेत्रं समासेन सविकारम् उदाहृतम्। अमानित्वम् अदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यम् आत्मविनिग्रहम् इन्द्रियार्थेषु वैराग्यम् अहङ्कार एव च अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःख दोषाणुदर्शनम् अनभिष्वङ्गः पुत्रदारगृहादिषु नित्यं च समचित्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तादेशसेवित्वम् आरतिर्जना संस्यति अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानम् इति प्रोक्तम् अज्ञानं यद् अतो अन्यथा ज्ञेयं यत् तत् प्रवक्ष्यामि यज्ञात्वा अमृतम् अश्नुते परं ब्रह्म न सत्तन्नासादुच्यते सर्वतः पाणिपदं तत्सर्वतो अक्षि शिरोमुखं सर्वतः श्रुतिमल्लोके सर्वम् आवृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तिर्च बहिरन्तश्च भूतानाम् अचरं चरम् एव च सूक्ष्मत्वाद् तद् अविज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तम् इव च स्थितं भूतभार्तृच तद्ज्ञेयं ग्राशिष्णु प्रभविष्णु च ज्योतिषाम् अपि तज्ज्योतिस्तमसः परम् उच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विस्थितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं च उक्तं समासतः मद्भक्ता एतद्विज्ञाय मद्भावयोपपद्यते प्रकृतिं पुरुषं चैव विधि अनादि उभावपि विकरांश्च गुणांश्चैव विधि प्रकृतिसम्भवान् कार्यकारणकर्तृत्वे हेतुः प्रकृति उच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजैर्गुणैः कारणं गुणसङ्गस्य सद् असद्योनिजन्मसु उपदष्टानुमन्ता च भर्ता भोक्ता महेश्वर परमात्मेति चापि युक्तो देहे अस्मिन् पुरुषः परः य एवं वेति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयो अभिजायते ध्यानेनात्मनि पश्यन्ति केचिद् आत्मना अन्ये संख्येन योगेन कर्मयोगेन चापरे अन्ये एवम् अजानन्तः श्रुत्वाणेभ्य उपासते ते अपि चातितारन्ति एव मृत्युं श्रुतिपरायणः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विधि भारतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनाश्यात् स्व अविनश्यन्तं यः पश्यन्ति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितम् ईश्वरं न हीनस्ति आत्मनात्मानं ततो याति परां गतिं प्रकृत्यैव च कर्माणि
क्रियमाणानि सर्वश यः पश्यति तथात्मानम् अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्थम् अनुपश्यति तत एवं च विस्तारं ब्रह्म सम्पद्यते तद अनादित्वान् निर्गुणत्वाद् परमात्मायम् अव्ययः शरीरोऽस्थो अपि कौन्तेय न करोति न लिप्यति यथा सर्वान् गतां सौक्ष्म्याद् आकाशं नोपलिप्यते सर्वत्राविष्ठितो देहि तथात्मा नोपलिप्यते यथा प्रकाशयते एकः कृत्स्नं लोकम् इमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुष भूतप्रकृतिर्मोक्षं च ये विदुर्यान्ति ते परं हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. Chapter 14 The Three Modes of Material Nature. Shri Bhagavan उवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यद्ज्ञात्वा मुनयः सर्वे परं सिद्धिम् इतो गतः इदं ज्ञानम् उपश्रित्य मम साधर्म्यम् अगतः सर्गे अपि न उपजायन्ते प्रलये न व्यथन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधामि अहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति यः तस्यां ब्रह्म महद्योनिरहं बीजः प्रदपितः सत्त्वं रजस्तम इति गुणः प्रकृतिसम्भवः निबध्नाति महाबाहु देहे देहिनामव्ययं तत्र सत्त्वं निर्मलत्वात् प्रकाश्यकम् अनामयं सुखसंगेन बध्नाति ज्ञानसंगेन चानघ रजोरागात्मकं विधि तृष्णसंगे समुद्भवं तन् निबध्नाति कौन्तेय कर्मसंगेन देहिनां तमस्त्व अज्ञानजं विधि मोहानां सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत सत्त्वं सुखे संजयति रजः कर्माणि भारत ज्ञानम् आवृत्य तु तमः प्रमादे संजयति युत रजस्तमश्चापि भूय सत्त्वं भवति भारत रजस्सत्त्वं तमश्चैव तमस्सत्त्वं रजस्तथा सर्वद्वारेषु देहे अस्मिन् प्रकाशः उपजायते ज्ञानं यदा तदा विद्याद् विवृद्धॄणां सत्त्वतम् इति युता लोभः प्रवृत्तिरारम्भः कर्माणाम् अशमः स्पृहः राजसी एतानि जायन्ति विवृद्धे भारतर्षभ अप्रकाशो अप्रवृत्तिश्च प्रमादो मोह एव च तमसि एतानि जायन्ति विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत्तदोत्तम विदायं लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गीषु जायते तथा प्रलयस्तमसि मूढयोनिषु जायते कर्मणः सुकृतयः स्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वात् संजयते ज्ञानं रजसो लोभ एव च प्रमादमोह तमसो भवति ज्ञानम् एव च ऊर्ध्वं गच्छन्ति सत्त्वस्थमध्ये तिष्ठसि राजस जघन्यगुणवृत्तियस्तद्धो गच्छन्ति तामस नान्यं गुणेभ्यः कर्तारं यदा दर्ष्टानुपश्यति गुणेभ्यश्चापरं वेति मद्भावं सोऽधिगच्छति गुणानेतान् अतीत्य तृण देहि देहसमुद्भवान् जन्ममृत्युजरा दुःखैर्विमुक्तो अमृतमश्नुते अर्जुन उवाच कैर्लिङ्गस्त्रीन् गुणान् एतान् अतीतो भवति प्रभु किम् आचरः कथं चैतां त्रीन् गुणान् अतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोह एव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणवर्तन्त इति एवं यो अवतिष्ठति नेङ्गते समदुःखसुखः स्वस्थः समलोष्टास्म काञ्चनः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मतः स्तुति मानपमानयो तुल्यस्तुल्य मित्रारिपक्षयो सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च यो अभिविचारेण भक्तियोगेन सेवते स गुणान् समतीतैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्यास्य च शाश्वतस्य च धर्मस्य सुखस्य एकान्तिकस्य च हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. Chapter 15 The Yoga of the Supreme Person. Shri Bhagavan Uvacha Shla Prabhupada ki jai, Shla Gurudev ki jai. Shri Bhagavan Uvacha Urdhvamulam adhah shakam ashwatham prahuravayam chandamsi yasya parnani yastvam veda sa vedavid
अधश्च ऊर्ध्वं प्रसृतस्तस्य शाखागुणप्रवृद्धः विषयप्रबालः अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थम् एनं सुविरूढमूलम् असङ्गशास्त्रेण दृढे चित्वा ततः पदं तत् परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तम् एव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृतपुराणी निर्माणमोह जितसङ्गदोष अध्यात्मनित्यविनिवृत्तकामः द्वन्द्वैर्विमुक्तः सुखदुःखसंज्ञैर्गच्छन्ति अमूढपदमव्ययं तत् न तद्भाष्यते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धामं परमं मम मामेवांशो जीवलोके जीवभूतसनातनः मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चापि उत्क्रमातीश्वरे गृहीत्वैतानि संयाति वायुर्गन्धान् इवाशयात् श्रोत्रं चाक्षुषस्पृशनं च रसनं गृहाणाम् एव च अधिष्ठाय मनश्चाहं विषयान् उपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं व गुणान्वितं विमूढनानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनाश्चैनं पश्यन्ति आत्मनि अवस्थितं यतन्तो अपि अकृतत्मानो नयनं पश्यन्ति अचेतसः यदादित्यगतं तेजो जगद्भाषयते अखिलं यच्चन्द्रामसि यच्चाग्नो तत्तेजो विधिमामकं गाम् आविश्य च भूतानि धारयामि अहम् ओजस पुष्णामि चौषधी सर्वसमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पञ्चामि अन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वे रमैव वेद्यो वेदान्तकृद्वेदवेद्याहं द्वाविमौ पुरुषं लोके क्षौर चाक्षर एव च क्षर सर्वभूतानि कुतस्थो अक्षर उच्यते उत्तमः पुरुषस्त्वन्य परमात्मेति उदाहृतः य लोकत्रयम् अविश्य बिभर्ति अव्यय ईश्वरः यस्मात्क्षरम् अतीतोऽहम् अक्षराद् अपि च उत्तमः अतोऽस्मि लोके वेदे च प्रार्थितः पुरुषोत्तमः यो माम् एवं सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावनेन भारत इति गुह्यतमं शास्त्रम् इदम् उक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत हरे कृष्ण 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 हरे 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 राम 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 हरे हरे श्री भगवानुवाच चैप्टर 16 डिवाइन एंड डेमोनियक नेचर श्रील प्रभुपाद की जय श्री गुरुदेव की जय श्री भगवानुवाच अभयं सत्त्वसंशुद्धिर्ज्ञान योग व्यवस्थित दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यम क्रोधस्त्याग शान्तिरपैशुनं दया भूतेषु अलोलुप्त्वं मार्दवं ह्रीर अचापलं तेज क्षमा धृति शौचम अद्रोहो नातिमानित भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्प अभिमानश्च क्रोधः पारुष्यम् एव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीं दैवी सम्पद्विमोक्षाय निबद्धायासुरीमता मा शुचः सम्पदं दैवीम् अभिजातो असि पाण्डवः द्वभूतसर्गो लोके अस्मिन् दैव आसुर एव च देवो विस्तारशः प्रोक्त आसुरं पार्थ मे शृणु प्रवृत्तिं च निर्वृत्तिं च जना न विदुर आसुरः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यं प्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किम् अन्यात् कम् हेतुकम् कामहेतुकम् एतं दृष्टिम् अवस्तभ्य नष्टात्मनो अल्पबुद्धयः प्रभवन्ति उग्रकर्माणः क्षयया जगतो अहितः कामान् आश्रित्य दुष्पूरं दम्भमानमदान्वितः मोहात् गृहीत्वा साद्ग्राहान् प्रवर्तन्ते शुचिव्रतः चिन्ताम् अपरिमेयं च प्रलयान्तम् उपाश्रितः कामोपभोगपरमा एतावत् इति निश्चितः आशापाश्यतैर्बद्धः कामक्रोधः परायणः ईहन्ते कामभोगार्थम् अन्येनार्थसञ्चयन् इदम् अद्य मया लब्धम् इमं प्राप्स्यसे मनोरथम् इदम् अष्टिदाम् अपि मे भविष्यति पुनर्धनम् आसो मया हतः शत्रुर्हनिष्ये चापरान् अपि ईश्वरो अहं भोगी सिद्धो अहं बलवान् सुखी आद्यो अभिजनवान् अस्मि को अन्यो अस्ति सादृशो मया यक्षे दास्यामि मोदिष्य इति अज्ञानविमोहितः अनेकचित्तविभ्रान्तमोह जालसमावृतः
प्रसक्तः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भावितः स्तब्धतनमानमदान्वितः यजन्ते नाम यज्ञस्ते दम्भेन विधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः माम् आत्मा परदेहेषु प्रद्विषन्तो अभ्यासूयकाः तानहं विषयतः क्रूरान् संसारेषु नराधमान् क्षिपामि अजस्रम् अशुभान् असुरीषु एव योनिषु आसुरीं योनिमपन्ना मूढजन्मनि जन्मनि माम प्राप्यैव कौन्तेय ततो यान्ति अधमां गतिं त्रिविधं नरकेस्येदां द्वारं नाशनम् आत्मनः कामक्रोधस्तथा लोभस्तस्मात् एतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारस्त्रिभिर्नरः आचरति आत्मनः श्रेयस्ततो याति परां गतिं यः शास्त्रविधिम् उत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितो ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुम् इहार्हसि। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। चैप्टर 17 द डिविजन्स ऑफ फेथ। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्वित तेषां निष्ठा तु का कृष्ण सत्वम् अहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां स्वभावच सात्विकी राजसी चैव तमसी चेति तां शृणु। सत्त्वानुरूपसर्वस्य श्रद्धा भवति भारत श्रद्धामयो अयं पुरुषो यो यच्छ्रद्धः स एव सः यजन्ते सात्विका देवान् यक्षराक्षांसि राजस प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनः अशास्त्रविहितां घोरं तप्यन्ते ये तपोजनः दम्भाहङ्कारसंयुक्तः कामरागबलान्वितः कर्षयन्तः शरीरस्थं भूतग्रामम् अचेतस माम चैवान्तः शरीरस्थं तान् विधि असुरनिश्चयान्। आहारस्त्व अपि सर्वस्य त्रिविधो भवति प्रिय यज्ञस्तपस्तथा दानं तेषां भेदम् इमं शृणु। आहुस्सत्त्वबलारोग्यसुखप्रीतिविवर्धनाः रस्याः स्निग्धाः स्थिरहृत्या आहारः सात्विकः प्रियः कत्व अमला लवनाति उष्ण तीक्ष्ण रूक्ष विदाहिनः आहार राजसेत दुःख शोकामय प्रादाः यात यामं गता रसं पुति पर्युषितां च यत् उच्छिष्टम् अपि चामेध्यं भोजनं तामसं प्रियम् अफलाकाङ्क्षिभिर्यज्ञो विधोदिष्टु य युज्यते यष्टव्यम् एवेति मनः समाधाय स सात्विकः। अभिसन्धाय तु फलं दम्भार्थम् अपि चैव यत् इज्यते भरत श्रेष्ठतं यज्ञं विधिराजसं विधिहीनम् असृष्टानं मन्त्रहीनम् अदक्षिणां श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। देवद्विजगुरुप्रज्ञ पूजानां शौचमार्जवं ब्रह्मचर्यम् अहिंसा च शरीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियं हितं च यत् स्वाध्यायाभ्यासनं चैव वाङ्मयं तप उच्यते। मनः प्रासादयः सम्यक्त्वं मौनम् आत्मविनिग्रहः भावसंशुद्धिरिति एतत् तपोमानसमुच्यते। श्रद्धया परया तप्तं तपस्तत् त्रिविधं नरः अफलाकाङ्क्षिभिर्युक्तैर्सात्विकं परिचीक्ष्यते। सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तद् इह प्रोक्तं राजसं चलम् अध्रुवम्। मूढग्राहेणात्मनो यत् पीडय क्रियते तपः परस्योत्सादनार्थं वा तत्तामसम् उदाहृतम्। दातव्यम् इति यद्दानं दीयते अनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं। यत्तु प्रत्युपकारार्थं फलम् उद्दिश्य व पुनः दीयन्ते च प्रतिक्लिष्टं तद्दानं राजसं स्मृतम्। अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतम् अव्यज्ञातं तत् तामसम् उदाहृतम्। ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः ब्रह्मणस्तेन वेदश्च यज्ञश्च विहितः पुरः तस्मादोमिति उदाहृत्य यज्ञदानतपः क्रिय प्रवर्तन्ते विधानोक्तः सततं ब्रह्मवादिनां। तद् इति अनभिसन्धाय फलं यज्ञतपः क्रिय दानक्रियाश्च विविधाः
क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सत् इति एतत् प्रयुज्यते प्रशयते कर्मणि तथा सच्चाब्दः पार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सद् इति च उच्यते कर्म चैव तद् अर्थीयां सद् इति एवाभिधीयते अश्रद्धाय हुतं दत्तं तपस्तप्तं कृतं च यत् असद् इति उच्यते पार्थ न च तत्प्रीत्य नो इह हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। श्रील प्रभुपाद की जय, श्रील गुरुदेव की जय। चैप्टर 18 द कंक्लूजन द परफेक्शन ऑफ रिनंसिएशन। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहस्त्यागं विचक्षणः। त्याज्यं दोषवद् इति एककर्म प्राहुर्मनीषिणः यज्ञदानः तपः कर्म न त्याज्यम् इति चापरे। निश्चयं शृणु मे तत्र त्यागे भारत सत्तम त्यागो हि पुरुषव्याघ्रः त्रिविधः सम्प्रकीर्तितः। यज्ञदानः तपः कर्म न त्याज्यं कर्म एव यत् यज्ञोदानं तपश्चैव पावनानि मनीषिणाम्। एतानपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतम् उत्तमम्। नियतस्य तु संन्यासः कर्मणो न उपपद्यते मोहात् तस्य परित्यागस्तामसः परिकीर्तितः। दुःखम् इति एव यत् कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यम् इति एव यत् कर्म नियतां क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव स त्यागः सात्विको मतः। न द्वेष्टि अकुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वसमाविष्टो मेधवी छिन्न संशयः। न हि देहभृतः शाक्यं त्यक्तुं कर्माणि अशेषतः यस्तु कर्मफलत्यागी स त्यागीति अभिधीयते। अनिष्टम् इष्टं मिश्रं च त्रिविधं कर्मणः फलं भवति अत्यागिनां प्रीत्य न तु सन्न्यासिनां क्वचित्। पञ्चैतानि महाबाहुकारणानि निबोध मे शङ्खे कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानं तथा कर्ता करणं च पृथग्विधां विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम्। शरीरवान् मनोभिर्यत्कर्म प्रारभते नरः न्यायं व विपरीतं वा पञ्चयते तस्य हेतवः। तत्रैवं सति कर्तारम् आत्मनं केवलं तु यः पश्यति अकृतबुद्धित्वान् न स पश्यति दुर्मतिः। यस्य नाहङ्कृत्यो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञात त्रिविधः कर्म च उदन करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः। ज्ञानं कर्म च कर्ता च त्रिविधे गुणे भतः प्रोच्यते गुणसङ्ख्यानि यथावत् शृणु तानि अपि। सर्वभूतेषु येनैकं भवाम् अव्ययम् ईक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विधि सात्विकम्। पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान् वेति सर्वेषु भूतेषु तज्ज्ञानं विधिराजसं। यत्तु कृत्स्नवदेकस्मिन् कार्ये सक्तमहेतुकम् अतत्त्वार्थवद् अल्पं तद् तामसम् उदाहृतं। नियतं सङ्गरहितम् अरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकम् उच्यते। यत् तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासां तद्राजसम् उदाहृतम्। अनुबन्धं क्षयं हिंसाम् अनपेक्ष्य च पौरुषं मोहाद् आरभ्यते कर्म यत् तत्तामसम् उच्यते। मुक्तसङ्गो नाहंवादी धृति उत्साह समन्वितः सिद्धि असिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते। रागी कर्मफल प्रेप्सुर्लुब्धो हिंसात्मको शुचि हर्षशोकान्वितः कर्ता राजसः प्रकीर्तितः। अयुक्तः प्रकृतः सप्तः शातो नैष्कृतितो आलसः विशदी दीर्घः श्रुत्री च कर्ता तामस उच्यते। बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानम् अशेषेण पृथक्त्वेन धनञ्जय। प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः स पार्थ सात्विकी। यया धर्मम् अधर्मं च कार्यं चाकार्यमेव च अयथावत् प्रजानाति बुद्धिः स पार्थ राजसी। अधर्मं धर्मम् इति या मन्यते
तामसावृत सत्त्वार्थान् विपरीतांश्च बुद्धिः स पार्थ तामसी धृत्या यया धारयते मनसा प्राणेन्द्रियक्रियायोगेन अव्यभिचारिण्य धृतिः स पार्थ सात्विकी यया तु धर्मकर्मार्थं धृत्या धार्यते अर्जुन प्रसंगेन फलाकाङ्क्षिर्धृतिः स पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदम् एव च न विमुञ्चति दुर्मेध धृतिः स पार्थ तामसी सुखं त्व इदानीं त्रिविधं शृणु मे भारतर्षभ अभ्यासाद् रमते यत्र दुःखान्तं च निगच्छति यत् तद् अग्रे विषम् इव परिणामे अमृतोपमं तत् सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रियसंयोगाद् यत् तद् अग्रे अमृतोपमं परिणामे विषम इव तत्सुखं राजसं स्मृतं यद् आग्रे चानुबन्धे च सुखं मोहानम् आत्मना निद्रालस्य प्रमादोत्थं तत् तामसम् उदाहृतं न तद् अस्ति पृथिव्यां वा दिवि देवेषु च वा पुनः सात्वं प्रकृतिजैर्मुक्तं यद् एभिः स्यात् त्रिभिर्गुणैः ब्राह्मणक्षत्रियविषं शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभावगुणैः समुदमस्तपश्चौचं क्षान्तिरार्जवमेव च ज्ञानं विज्ञानम् आस्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चापि पलायनं दानम् ईश्वरभावश्च क्षत्रं कर्म स्वभावजम् कृषिगोरक्षवाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रास्यापि स्वभावजं स्वे स्वे कर्माणि अभिरतः संसिद्धिं लभते नरः स्वकर्म निरतः सिद्धिं यथा विन्दन्ति तत् शृणु यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तम् अभ्यर्च्य सिद्धिं विन्दन्ति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुतिष्ठात् स्वभावनियतं कर्म कुर्वान्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषम् अपि न त्यजेत् सर्वारम्भः हि दोषेण धूमेनाग्निरिवावृतः असक्तबुद्धिर्सर्वत्र चितात्मविगतः स्प्रिय नैष्कर्म्यसिद्धिं परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठ मे ज्ञानस्य या परः बुद्ध्या विशुद्धया युक्तो धृत्या मानं नियम्य च शब्दादीन् विषयांस् त्यक्त्वा रागद्वेषो व्यूढस्य च विविक्ता सेवी लघु आशीयत वा कायमानस ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतप्रसन्नात्मनः शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या माम् अभिजानाति यावान् यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तद् अनन्तरं सर्वकर्माणि अपि सदा कुर्वाणि मद्व्यपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदम् अव्ययं चेतसा सर्वकर्माणि मयि सन्नस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि यथा चेत् त्वम् अहङ्कारं न श्रोष्यसि विनक्ष्यसि यदहङ्कारम् आश्रित्य न योत्स्य इति मन्यसे मिथ्यायस्य व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धः स्वेन कर्मणः कर्तुं नेच्छसि यन्मोहात् करिष्यसि अवसो अपि तत् ईश्वरः सर्वभूतानां हृदये अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यत्रारूढानि मायया तम् एव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परं शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्यात् गुह्यतरं मया विंश्रेतादाशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूय शृणु मे परमं वच इष्टोऽसि मे दृढाम् इति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वं सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते नातपस्काय न भक्ताय कदाचन न चाशुश्रवे वाच्यं न च मां यो अभ्यासूयते य इदं परमं गुह्यं मद्भक्तेषु अभिधस्यति भक्तिं मयि परं कृत्वा मम एवैष्यति असंशयः न च तस्मान् मनुष्येषु कश्चिन् मे प्रियकृतम् भवेति न च मे तस्मात् अन्यः प्रियतरो भुवि अध्येष्यते च य इमं धर्म्यं संवादं
आवो यः ज्ञानयज्ञेन तेनाहम् इष्टः स्वम् इति मे मतिः। श्रद्धावान् अनसूयश्च शृण्वाद् अपि यो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणां। कश्चित् एतत् श्रुतां पार्थ त्वैकाग्रेण चेतसा कश्चित् अज्ञानसम्मोह प्राणष्टास्ते धनञ्जयः। अर्जुन उवाच नष्टमोह स्मृतिर्लब्धः त्वत् प्रसादान्मयाच्युत स्थितोऽस्मि गतः सन्देहः करिष्ये वचनं तव। सञ्जय उवाच इति हम वासुदेवस्य पार्थस्य च महात्मनः संवादम् इमम् औश्रायम् अद्भुतं रोमहर्षणं। व्यासप्रसादात् श्रुत्वानेतद्गुह्यम् अहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं। राजन् संस्मृत्य संवादम् इमम् अद्भुतं केशवार्जुन पुण्यम् अर्जुनयोः पुण्यं हरिष्यामि च मुहुर्मुहुर्। तच्च संस्मृत्य रूपम् अति अद्भुतं हरेः विस्मयो मे महान् राजन् हरिष्यामि च पुनः पुनः। तत् यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयोर्भूर्भूतेर्ध्रुवनीतिर्मतिर्मम। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। Thank you.